ॐ नमो भगवते वासुदेवाय चतुर्थनिष्कन्दः अष्टाविंशोऽध्यायः प्रभूनन्दकुमारो मे स्वामिनी वृषभानुजा कृतार्थोऽहं कृतार्थोऽहम् कृतार्थोऽहं शंशयः नारद उवाच सैनिकाभयनाम्नो ये बर्हिस्मिन्दिष्टकारिणः प्रज्वारकालकन्याभ्यां विचेरुरवनीमिमां त एकदातुरभषा पुरञ्जनपुरीं नृप रुदुर्भौमभोगाढ्यां जरत्पन्नपालिताम् कालकन्यापि बुभुजे पुरञ्जनपुरं बलात् ययाविभूतः पुरुषः सद्यो निःसारता तयोपभुज्यमानां वै यवनः दिशं द्वारभिः प्रविश्य शुभृशम् पार्दयन् सकलां पुरीम् तस्यां प्रपीड्यमानायाम् अभिमानीपुरञ्जनः अवापोरुविधास्तापान् कुटुम्बी ममताकुलः कन्योपगूढो नष्टश्रीः कृपणो विषयात्मकः नष्टप्रज्ञो हतैश्वर्यो गन्धर्वयवनैर्बलात् विशीर्णां स्वपुरीं वीच्छ प्रतिकूलान्नाद्रतान् पुत्रान् पौत्रानुगामात्यान् जायां च गतसौहृदाम् आत्मानं कन्ययाग्रस्तं पञ्चाला दुरन्तचिन्तामापन्नो न लेभे तत्प्रतिक्रियां कामानभिलषन् दीनो यातयामाश्च कन्यया विगतात्मगतिस्नेह पुत्रदाराश्च लालयन् गन्धर्वयवनाक्रान्तां कालकन्योपमर्दितां हातुं प्रचक्र राजा ताम्पुरीमनिकामतः भयनाम्नोऽग्रजो भ्राता प्रज्वारः प्रत्युपस्थितः ददाह ताम्पुरीं कृत्स्नां भ्रातुः प्रियचिकीर्षया तस्यां सन्दह्यमानायां शपौरः सपरिच्छदः कौटुम्बिकः कुटुम्बिन्या उपातप्यतसान्वयः परुद्धायतनो ग्रस्तायां कालकन्यया पुर्यां प्रज्वारसंसृष्टः पुरपालुन्वतप्यत नशे केशो वितुं तत्र पुरकृच्छ्रुर्विपथुः गन्तुमैच्छत्ततो व्रच्छ कूटरादिवशानलात् शिथिलावयवो यर्हि गन्धर्वैर्हृतपौरुषः यवनैरर्भिराजन् उपरुद्धोरुदः दुहित्रः पुत्रपौत्रांश्च जामि जामार्त्रसा पार्षदान् स्वत्वावशिष्टं यत्किञ्चिद् ग्रहकोशपरिच्छदम् अहं ममेति स्वीकृत्य ग्रहे कुमतिर्ग्रही दद्यौ प्रमदयादीनो विप्रयोग उपस्थिते लोकान्तरं गतवती मय्यनाथा कुटुम्बिनी वर्तिष्यते कथं त्वेषा बालका न ना मयि भुङ्क्ते नास्नाते स्नाते मत्परा मैरुष्टे रुष्टे सुसन्त्रस्ता भर्स्तिस्ते यत वाग्भयात् प्रबोधयति मा विज्ञं व्युसिते शोककर्षिता वीरसूरपि नेष्यति कथं नुदारकादीना दारकीर्वापरायणाः वर्तिष्यन्ते मयि गते भिन्ननाव इवो दधौ एवं कृपणया बुद्ध्या शोचन्तमतदर्हणं ग्रहीतुं कृतधीरेण भयनामाव्यपद्यत पशुवध्यवनैरे स नीयमानः स्वकंक्षयम् अन्वद्रवन्नुनपथा शोचन्तो वृषमातुराः पुरीं विहायोपगत उपरुद्धो भुजङ्गमः यदा तमेवानुपुरी विशीर्णा प्रकृतिं गता विकृष्यमाणः वृषभं यवनेन बलीयशा नाविन्दत्तमशाविष्टः शखायं सुहृदं पुरः तं यज्ञपशवोनेन ये दयालुना कुठारैश्चिच्छुदु क्रुद्धा स्मरन्तोमीवमश्यतत् अनन्तपारेतमसी मग्नो नष्ट शमः शाश्वतीरनुभूयार्तिं प्रमदाशङ्गदूषितः तामेव मनसाग्रहणं बभूव प्रमदोत्तमा अनन्तरं विदर्भश्च राजसिंहस्य वेश्मनि उपये मे वीर्यपणां वैदर्विमलयध्वजः युधि निर्जित्य राजन्यान् पाण्ड्यः परपुरञ्जयः तस्यां स जनयाञ्चक्र आत्मजामशते क्षणां यवीयशः सप्तश्रुतान् सप्तद्रविडभूभृतः एकैकशाभवत्तेषां एक राजन्नर्बुदमर्बुदं भोक्ष्यते यद्वंशधरैर् महीमनवन्तरं परम् अगस्त्यः प्राग्दुहितरमुपये मे धृतव्रतां यस्यां दृणच्युतो जात इद्मवाहात्मजो मुनिः विभज्यतनयेभ्य स्मां राजर्षिर्मलयध्वजः आर्य स कुलाचलम् हित्वा गृहान् सुतान् भोगान् वैधर्भीमधिरे क्षणाम् अन्वधावत पाण्डेशम् ज्योत्स्ने वरजनीकरम् तत्र चन्द्रवशा नाम ताम्रपर्णीवटोदका तत्पुण्यसलिलैर्नित्यम् उभयत्रात्मनो कन्दाष्टिर्भिर्मूलफलैः पुष्परळैः स्रणोदकैः वर्तमानः सनैर्कागात्र कर्षनं तप आस्थितः शीतोष्णवातवर्षाणि छुत्प्यपासे प्रिया प्रिये सुख दुःखे इति द्वन्द्वान् तपसा विद्यया पक्व कषायो नियमैर्यमहि युयुजे ब्रह्मळ्यात्मानं विजिताच्छानिलाशयः आस्ते स्थाणुरिवैकत्र दिव्यम्बर्षशतं स्थिरः वासुदेवे भगवति नान्यद्वेदोद्वहन् रतिम् सव्यापकतयात्मानं व्यतेरिक्ततयात्मनी व्यतिरिक्ततयात्मनि विद्वान् स्वप्न इवामर्श साक्षिणं विररामः साक्षाद्भगवतोक्तेन गुरुडा हरिळानृप विशुद्धज्ञानदीपेन स्फुरता विश्वतोमुखम् परे ब्रह्मणि चात्मानं परं ब्रह्म तथात्मनि वीक्षमाणो विहायेच्छाम् अस्मादुपररामः पतिं परमधर्मज्ञं वैधरविमलयध्वजं प्रेम्णा पर्यचरद्धित्वा भोगांसापतिदेवता चिरवासाव्रतच्छामा वेणीभूतशिरोरुहा वभावुपपपतिं शान्ता शिखा शान्तमिवानलम् अजानति प्रियतमं यदोपरतमङ्गना सुस्थिरासनमाशाध्य यथा पूर्वमुपाचरत् यदा नोपलभेताङ्घ्रा पत्युरर्चति आसीत् संविघ्नहृदया यूथभ्रष्टा मृगी यथा आत्मानं शोचति दीनम् अबन्धुं विक्लवास्रुभिः स्तनावाशश्च विपिने सुस्वरं प्ररुरुदशा उत्तिष्ठोत्तिष्ठ राजर्षे इमामुदधि दशुभ्यः छत्रबन्धुभ्यो बिभ्यतिं पातुमर्हसि एवं बिलपती बाला विपिनेऽनुगता पतिं पतितापादयुर्भर्तु रुदत्यश्रूल्यवर्तयत् चितिं दारुमयीं चित्वा तस्यां पत्युः कलेवरम् आदिप्यचानुमरणे विलपन्तीमनो दधे तत्र पूर्वतरः कश्चित्सखा ब्रह्माण आत्मवान् वल्गुना साम्ना तामाह रुदतीं प्रभो ब्राह्मण उवाच का त्वं कस्याशि वायं शयानो यस्य शोचशी जानाशि किं शखायं मां ये नाग्रेऽपि चरथः अपि स्मरसि चात्मानम् अविज्ञातशखं शखे हित्वा मां पदमन्विच्छन् भौमभोगरतो गतः हंसावहं च त्वं चार्य सखायौ मानशायनौ अभूतामन्तरावौकः सहस्रपरिवत्सरान् स त्वं विहाय मां बन्धो गतो ग्राम्यमतिर्महीं विचरणपदमद्राक्षीः कयाचिन्निर्मितं स्त्रियः पञ्चारामं नवद्वारम् एकपालं त्रिकोष्ठकं षट्कुलं पञ्चविपलं पञ्चप्रकृतिस्त्रीधवं पञ्चेन्द्रियार्था आरामा द्वारः प्राणा नवप्रभो तेजोपन्नानि कोष्ठानि कुलम् इन्द्रियसङ्ग्रह विपलस्तु क्रियासक्तिर्भूतप्रकृतिरव्यया शक्त्यधीशः पुमास्त्वत्र प्रविष्टो नावबुध्यते तस्मिंस्त्वं रामया स्पृष्टो रममाणो श्रुतस्मृतिः तत्सङ्गादिदृशीं प्राप्तो दशां पापीयशीं प्रभो न त्वं विदर्भदुहिता नायं वीरः सुहृत् तव न पतिस्त्वं पुरञ्जन्या रुद्धो नवमुखेयया माया सा मया स्रष्टा यत्त्वमांसं स्त्रियं सतीं मन्यसे नोभयं यद्वै हंसोपश्या अहं भवान्न चान्यस्त्वं त्वमेवाहं विचक्षुभो न नौ पश्यन्ति जातु जातुमनागशीपि यथा पुरुष आत्मानम् एकमादर्शचक्षुषुः द्विधा भूतमवेच्छेत तथैवान्तरमावयोः एवं समानसोऽ हंसो हंसेन प्रतिबोधितः स्वस्थस्तद्व्यविचारेण नष्टा मापपुनः स्मृतिं बर्हिस्मन्नेतदध्यात्मं पारोच्छ्येण प्रदर्शितं प्रियो देवो भगवान् विश्वभावनः इति जय जय श्रीमद्भागवते महापुराणे पारमहंष्यां संहितायां चतुर्थैष्कन्दे पुरञ्जनोपाख्याने अष्टाविंशोत्सवः श्रीकृष्णार्पणम् अस्तु ॐ नमो भगवते वासुदेवाय हरि ओं तत्सत्